ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषुः शिवतमा शिवं बभूवते धनुः। शिवाचरव्या यातवतया नो रुद्रमृडया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवासन्तमया ग्रीशन्ताभिशाकशीः। यामिषुं गिरिशन्तहस्तेऽभिवर्ष्यस्तवे। शिवाङ्गिरित्रतां कुरु माहिगुंसे पुरुषं जगतो। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतो। अध्यवोचदधिभक्ता प्रथमो दैव्यो विशको। अहीगुश्च सर्वाञ्जम्बयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुणवत बभ्रुस्सु मङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षश्रिताः सहस्रशो वैशागुं हेडयीमहे। असव्यो वसत्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे। अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च तन्वनस्त्वमवयोरात्नयोर्ज्यां। याश्च ते हस्तैषवपराता भगवो वपाम्। अवतत्यदनुस्त्वगुं सहस्राक्षशते शुधे। निशीर्य शिल्यानां मुखा शिवो नः सुमना भवाम्। विज्यं धनुःकपद्धिनो विशल्यो बाणवागुम् उताम्। अनेशन्नस्येषव आभुरस्य निषङ्गतिः। या ते हेतिर्मीडष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधाय नातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो यशिस्तवारे अस्मन्निधेहितम्। शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बब्लुसाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाभिने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय मनानां पतये नमो नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्धयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने एस्तेनानां पतये नमो नमो निषङ्घिन श्रुतिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूणां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रुकाविभ्यो जिगागुं सद्यो मुष्णतां पतये नमो नमोऽस्ति मध्यो नक्तञ्चरभ्यप्रकुन्तानां पतये नमो नम उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नम इषुमध्यो धन्वाविभ्यश्च वो नमो नम आतन्वान्येभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्यो विषयद्भ्यश्च वो नमो नमोऽस्यद्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठभ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम गुणाभ्यस्तृगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो
नमो घनेभ्यो घनपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतेभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यस्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीडुष्टमाय शेषुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्वने च नमो अग्र्याय च प्रथमाय च नम आसवेशाजिराय च नमः सेघ्र्याय च सेभ्याय च नम ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्बाय च नमो जघन्याय च बुध्न्याय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुसेनाय च सुरथाय च नमः सूराय चावविन्दते च नमो वर्मिने च वरूदिने च नमो बिल्मिने च कवचिने च नमः श्रुताय श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृचाय च नमो धूताय च प्रहिताय च नमो निषङ्घिने शेषुधिमते च नमस्तेक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईद्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः सङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्खराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेऽध्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नम आतार्याय च लाध्याय च नमः शस्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमो पगुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागुंहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नेरलोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चन ममतो या ते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तयानो मृतजीवसे इमागुं रुद्राय तपसे कवर्धिने क्षयद्वीराय प्रवरामहे मतिं यदा नस्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो मयस्कृति क्षयद्वीराय नमसा विधेमते
यच्चञ्चयोश्च मनुरायजे पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुत मानो अर्भकं मानवुक्षन्तमुत मानवुक्षितं मानो बधेऽप्यतरं मोतमातरं प्रिया मानस्तनुवो रुद्धरीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदीर्हविष्मन्तो नमसा विधेमते आराध्ये गोऽग्नवत्पुरुषघ्ने क्षयद्वीराय सुं नमस्मेते अस्तु रक्षा च नो अधिश देव ब्रूह्यदाश नः शर्म यच्चद्विवरः स्तुहि श्रुतं गत्तसदैयुवानं मृगन्नभीममुपहन्तु मुग्रं मृडाचरित्रे रुद्धस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीर्वस्तोकायतनयाय मृडया मीडिष्टमशिवतमसि वो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहीं विकृतविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवत्पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषाघुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवासितिकण्ठादिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कबद्धिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनानो ये पधां पतिरक्षय ऐलवृधा युव्युधः ये तीर्थानि प्रसरन्तु शुकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिश्वस्तेभ्यो दश प्रासेद् दश दक्षिणा दश प्रतीसेद् दशो देशे दशोर्ध्वास्तेभ्यो नमस्तेनो मृडयन्तु तेयं जिस्मो यश्च नो द्वेष्टितं वो जम्भे दधामि त्रयम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु यो रुद्रो अग्नौ यो अप्सुयवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुस्तु हि यस्विषुसुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रन्नमो ओभिर्देवमस्रन्धुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वे एषजोयगुं शिवाभिमर्शिनः एते सहस्रमयुतं पाशा मृत्यो मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वानवैजामहे मृत्यवे स्वाहा प्राणानां घ्रन्दिरसिरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो ॐ शान्तिः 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 ॐ अग्ना विष्णु सजोषसेमा वर्धन्तु वाङ्गिरः धुम्नैर्वाजे विरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रशतिश्च मे दीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे शावश्च मे सुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पाणश्च मे व्यानश्च मे सुश्च मे चित्तञ्च मे आदीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे ओजश्च मे सहश्च मे आयुश्च मे जरा च मे आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंच च मे शरीराणि च मे ज्यैष्ठ्यञ्च मे आधिपत्यञ्च मे मन्युश्च मे वामश्च मे मश्च मे मश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे ध्रागुया च मे वृद्धञ्च मे वृद्ध्यश्च मे सत्यञ्च मे श्रद्धा च मे जगश्च मे धनञ्च मे वशश्च मे तिशश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणं च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भोषश्च मे सुखञ्च मे सुपदञ्च मे रुद्धञ्च मे रुद्धिश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे
शञ्च मे मयश्च मे प्रियञ्च मे अनुकामश्च मे कामश्च मे सुमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे तुतुश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे शीरञ्च मे लयश्च मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्तञ्च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊर्क्ष मे सुनृता च मे पयश्च मे रसश्च मे कृतञ्च मे मधु च मे शक्तिश्च मे सपीतिश्च मे कृषिश्च मे वृश्चिश्च मे जैत्रञ्च मे उदुध्यञ्च मे रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे भौच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे कुतुश्च मे कूयवाश्च मे नञ्च मे क्षुच मे बृहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीसञ्च मे तपश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मे आपश्च मे वीरुदश्च मे ओषधयश्च मे कृष्टपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञकल्पन्ता वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुस मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्दश्च मे सोमश्च मे इन्दश्च मे सविता च मे इन्दश्च मे सरस्वती च मे इन्दश्च मे पूषा च मे इन्दश्च मे बृहस्पतिश्च मे इन्दश्च मे मित्रश्च मे इन्दश्च मे वरुणश्च मे इन्दश्च मे त्वष्टा च मे इन्दश्च मे धाता च मे इन्दश्च मे विष्णुश्च मे इन्दश्च मे शनौ च मे इन्दश्च मे मरुतश्च मे इन्दश्च मे विश्वे च मे देवा इन्दश्च मे पृथिवी च मे इन्दश्च मे अन्तरिक्षं च मे इन्दश्च मे द्यौश्च मे इन्दश्च मे दिशश्च मे इन्दश्च मे मूर्धा च मे इन्दश्च मे प्रजापतिश्च मे इन्दश्च मे अगुंसश्च मे रश्मिश्च मे राभ्यश्च मेऽधिपतिश्च मे पागुंसश्च मेऽन्तर्यामश्च मे इन्द्रवायवश्च मे मैत्रावर्णश्च मे आश्नश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानश्च मे ऋतुग्रहाश्च मे दिग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सरस्मे सावित्रश्च मे सतमे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीपतश्च मे हार्योजनश्च मे यज्ञश्च मे बर्हिश्च मे वेदिश्च मे दिष्ण्याश्च मे सुसश्च मे सवसाश्च मे ग्रावाणश्च मे स्वरोचोर्वाश्च मे दिशवने च मे ध्रुवकलशश्च मे वायुव्यान् च मे पूतभृश्च मे आधवनीयश्च मे आग्नेयेन्द्रञ्च मे हविर्दानञ्च मे गृहाश्च मे सतश्च मे पुरोडाशाश्च मे पचिताश्च मे वृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे सक्वरीरङ्गुलयोदिश्च मे यज्ञेन कल्पन्तामृच्च मे सावच मे स्तोमश्च मे युजुश्च मे दीक्षा च मे तपश्च व्रतञ्च मे होरात्रयोः दृष्ट्याम् बृहदन्तरे च मे यज्ञेन कल्पेतां गर्भाश्च मे वत्सा च मे त्रयविश्च मे त्रयवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविच्च मे पञ्चावी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्टवाच्च मे पष्टौही च मुक्षा च मे वशा च मृषवश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च मे आयुर्यज्ञलवतां प्राणो यज्ञेनक्लपतामपानो यज्ञेनक्लपतां व्यानो यज्ञेनक्लपतां चक्षुर्यज्ञेनक्लपतागस्रोत्रै यज्ञेनक्लपतां मनो यज्ञेनक्लपतां वा यज्ञेनक्लपतामात्मा यज्ञेनक्लपता यज्ञो यज्ञेन कल्पताम् एका च मे तिस्सच्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविगुंचतिश्च मे त्रयोविगुंचतिश्च मे पञ्चविगुंचतिश्च मे सप्तविगुंचतिश्च मे नवविगुंचतिश्च मे एकत्रिगुंचश्च मे त्रयस्त्रिगुंचश्च मे सतस्मेष्टौ च मे द्वादश च मे षोडश च मे विगुंचतिश्च मे चतुर्विगुंचतिश्च मेष्टाविगुंचतिश्च मे द्वात्रिगुंचश्च मे षट्त्रिगुंचश्च मे चत्वारिगुंचश्च मे चतुश्चत्वारिगुंचश्च मेष्ठाचत्वारिगुंचश्च मे वाजश्च प्रसवश्चापिजश्च कतश्च शुभश्च मूर्धा च व्यस्न्यश्चान्त्यायनश्चान्त्यश्च भुवनश्चाधिपतिश्च इडा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुक्तामदानसगुंस तद्विश्वे देवासोक्तवाच पृथिमातर्मा माहि गुंसेर्मधुमनिष्ये मधुजनिष्ये मधु वक्ष्यामि मधु वदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्या मनुष्ययभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः शान्तिः शान्तिः।